आतु प्रणतरक्षायां विलम्बमसहन्निव सदा पञ्चायुधीं बिभ्रत्सनः श्रीरङ्गनायकः। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः। स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं व्यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शांति। अधुना समासवादः प्रस्तूयते। यह तावत् व्याससूत्रघटशीभूतस्य ब्रह्मजिज्ञासेति समस्य प्रतिपदार्थो विशदीक्रियते। तत्र ब्रह्मजिज्ञासा इति समासस्थले ब्रह्मपदस्य ब्रह्मविषयके लक्षणाम् अभ्युपगम्य निर्वाहपक्षः एकः। लक्षणाया अभावेपि युक्तषष्ठीविभक्तिस्मरणम् अभ्युपगम्य विषयविषयीभावस्य संसर्गतया भानम् अभ्युपगम्य समासे शक्तिम् अभ्युपेत्य वा निर्वाहपक्षः त्रयः। एतत् पक्षचतुष्टयमपि श्रुतप्रकाशिकायां स्थितम्। अत्र कस्मिन् पक्षे भाष्यादिस्वारस्यं कस्मिंश्च नेत्ययमंशो विचार्यते। तथा हि तत्रैवं जिज्ञासाधिकरणभाष्यं ब्रह्मणो जिज्ञासा ब्रह्म जिज्ञासा ब्रह्मण इति कर्मणि षष्ठी कर्तृकर्मणः कृतीति विशेषविधानात् यद्यपि सम्बन्धसामान्यपरिग्रहेऽपि जिज्ञासायाः कर्मापेक्षत्वेन कर्मार्थत्वसिद्धिः तथाप्याक्षेपतः प्राप्तादभिधानिकस्यैव ग्राह्यत्वात् कर्मणि षष्ठी गृह्यते इति। ननु अत्र भाष्ये विग्रहप्रदर्शनपुरस्सरं तद्घटकषष्ठ्यर्थवर्णनमयुक्तम्। समासघटकपदप्रतिपाद्यार्थस्यैव वक्तव्यत्वात् विग्रहप्रदर्शनस्य तदर्थवर्णनस्य वा सूत्रार्थे उपयोगाभावात्। व्याख्यानं हि शाब्दबोधहेतुभूतपदजन्यपदार्थोपस्थितिजनकवृत्तिग्रहसम्पादकतया उपयुज्यते। वृत्तिश्च शक्तिलक्षणा अन्यतरसम्बन्धः। तथा च व्याख्यानं तादृश उपस्थितिहेतुपूर्वकवृत्तिग्रहजनकं शक्तिग्राहकं लक्षणाग्राहकश्चेति द्विविधम्। तत्र आद्यं यथा अत्रायमथशब्द आनन्तर्ये भवतीति अत्र आनन्तर्य इति सप्तम्याः शक्तिनिरूपकत्वरूपवाचकत्वार्थकतया तस्य भूधात्वर्थे धर्मे अभेदेन अन्वयात् तस्य आख्यातार्थाश्रयत्वे तस्य च प्रथमान्तार्थे अथ शब्दे स्वरूपसम्बन्धेन अन्वयात्। एतत् सूत्रघटकीभूत अतः शब्दशिरस्का भिन्नः अथ शब्द आनन्तर्यवाचकत्वाभिन्नधर्मवान् इति बोधः। अत्र इतीदं पदस्य अद्य सूत्रपरतया सप्तम्या घटकत्वार्थकत्वाद्यंश शब्दस्यान्तःशब्दशिरस्कः इत्यर्थात्। न च इदमः प्रत्यक्षगतम् इत्युक्तरीत्या प्रत्यक्षविषयत्वावच्छिन्नवाचकत्वेऽपि इदं शब्दस्य नातःशब्दशिरस्कत्वावच्छिन्नवाचकत्वम् इति तत्प्रतिपादकश्रुतप्रकाशिकाविरोध इति वाच्यम्। प्रत्यक्षविषयतावच्छेदकत्वोपलक्षितधर्मावच्छिन्ने इदमः शक्त्यङ्गीकारेण प्रकृते अतः शब्दशिरस्कस्यैव तादृशधर्मवत्वात्। अतः शब्दशिरस्कत्वञ्च
तदव्यवहितपूर्वकालवृत्तित्वं सिद्धान्ते कालस्य सर्वेन्द्रियजन्यप्रत्यक्षविषयत्वाङ्गीकारात् तस्य श्रोत्रेन्द्रियजन्यप्रत्यक्षविषयतावच्छेदकत्वसम्भवात् न विरोधः। एवञ्च अस्य अचिन्त्यविविधविचित्ररचनस्य नियतदेशकालफलभोगब्रह्मादिस्तम्भपर्यन्त क्षेत्रज्ञमिश्रस्य जगतः इति जन्माद्यधिकरणभाष्यं सङ्गच्छते। प्रत्यक्षविषयतावच्छेदकीभूत विविधविचित्ररचनाद्यवच्छिन्ने इदं शब्दस्य शक्तेरुक्तत्वात्। अथ उक्तरीत्या आनन्तर्यमात्रस्य अथ शब्दार्थत्वे कर्मविचारानन्तर्यस्य कथं लाभः? न च प्रक्रान्तक्रियानन्तर्य अथ शब्दार्थः चैत्रेण पच्यते अथ भुज्यते इत्यादौ पाकानन्तर्यस्य भोजने प्रतीतेः। तथा च सिद्धान्ते कर्मब्रह्ममीमांसयोः ऐकशास्त्रि अङ्गीकारेण एकग्रन्थत्वात् अथातो धर्मजिज्ञासा इति कर्मविचारस्य प्रक्रान्तत्वान्न अनुपपत्तिरिति वाच्यम्। तथा सति प्रक्रान्तक्रियाणाम् अनुगमकरूपाभावेन अथ शब्दस्य शक्त्यानन्त्यापत्तेः न च ध्वंसाधिकरणकालवृत्तित्वं तादृशकालो वा अथ शब्दार्थः। पूर्वग्रन्थादिसूत्रस्थ धर्मजिज्ञासापदानुषङ्गात् तदुपस्थापितस्य धर्मविचारस्य अथ पदार्थैकदेशध्वंसे प्रतियोगितासम्बन्धेन अन्वय अङ्गीकारात् विशिष्टलाभ इति वाच्यम्। तथापि चैत्रेण पच्यते अथ भुज्यत इत्याद्युक्तस्थले पाकानन्तर्यस्य अलाभात् आपत्तेः। पाकस्य आख्यातार्थे विशेषणतया अन्वितत्वेन एकत्र विशेषणतया अन्वितस्य अन्यत्र विशेषणतया अन्वयायोगात् इति चेन्न स्वपूर्ववाक्यस्थधातुतात्पर्यविषयतया अवच्छेदकत्व उपलक्षितस्य धर्मावच्छिन्नक्रियानन्तर्ये अथशब्दस्य शक्तिस्वीकारेण अनुपपत्त्यभावात् बुद्धिविषयतावच्छेदकत्वोपलक्षित धर्मावच्छिन्न वाचकतदादिपदानामिव शक्त्यैक्यसम्भवात् स्वपदम् अथ शब्दपरम्। वस्तुतस्तु मीमांसकमतानुरोधेन सिद्धान्ते पदजन्यपदार्थोपस्थिति विषयस्येव पदान्तराप्रयुक्तार्थापत्तिविषयस्यापि शाब्दबोधे भानम् उपेयते। घटेन जलमाहरा इत्यादौ जलहरण अन्यथानुपपत्त्या आक्षिप्तस्य छिद्देतरत्वस्य ग्रहादौ शाब्दबोधविषयित्वाङ्गीकारात्। अत एव स्वर्गकामो यजेत इत्यादौ स्वर्गकामकृतिसाध्यत्वं यागस्य स्वर्गसाधनत्वं विना अनुपपन्नम् इत्यर्थापत्तिविषयस्यापि स्वर्गसाधनवत्वस्य यागादौ शाब्दबोधे भानम् उपेयते। विधेः कृतिसाध्यत्वमात्रार्थतावादिभिः मीमांसकैः। अतः तदनुयायिभिः अस्माभिरपि तथैव अभ्युपगम्यते। अत एवोक्तं सर्वार्थसिद्धौ यागादिगतं कार्यत्वमेव लिङ्गवाच्यत्वं तच्च इष्टस्य कृत्यधीनात्मलाभत्वं कृतिसाध्यत्वम् इत्यर्थः। अयञ्च विषयो विधिवादे स्पष्टः। प्रकृते ब्रह्मविचारस्य कर्मविचारं विना अनुपपन्नत्वात् कर्मविचारस्य अर्थापत्तिसिद्धस्य
ध्वंसाधिकरणकालवृत्तित्वरूप आनन्तर्यघटकध्वंसे प्रतियोगितया अन्वयाभ्युपगमात् कर्मविचारानन्तर्यलाभः। अत एव भाष्ये आनन्तर्यमात्रे शक्तिरुक्ता न तु कर्मविचारानन्तर्ये। तत्र श्रुतप्रकाशिता च ब्रह्मजिज्ञासापदसामर्थ्यात् पूर्वभागविचाररूपप्रवृत्तविशेष आक्षिप्तः इति लक्षणाग्राहकत्वं व्याख्यानं यथा यस्मिन् शब्द एव प्रमाणं न भवति तदशब्दम् आनुमानिकं प्रधानम् इत्यर्थः इति ईक्षत्यधिकरणभाष्यं। तत्र बहुव्रीहिसमासोत्तरपदलक्ष्ये प्रधाने शाक्यसम्बन्धरूपलक्षणायाः प्रतिपादनात् तत्र स्वसमानविषयकत्वसम्बन्धेन अनुमतिविशिष्ट अन्योयः स्वजन्यबोधः तद्विषयत्वसम्बन्धावच्छिन्न शाब्दनिष्ठ प्रतियोगिताकाभावत्वेन प्रधानमशब्दयिमिति समुदायार्थः। न च सर्वेषां शब्दजन्यज्ञानानां स्वसमानविषयकत्वसम्बन्धेन यत्किञ्चित् अनुमितिविशिष्टत्वात् तद्विशिष्टान्यबोध एव प्रसिद्ध इति वाच्यम्। आगमानुपजीव्यनुमितेरेव अनुमितिपदेन विवक्षणात् तादृश अनुमितिविशिष्टजन्यबोधश्च यः सर्वज्ञः सर्ववित् इत्याद्य आगमजन्य एव प्रसिद्धः। न च ईश्वरः सर्वज्ञः सर्वकार्यकर्तृत्वात् ईश्वरः सर्वज्ञः शास्त्रकर्तृत्वादित्यादिस्थलीयानुमिति विशिष्ट एव तादृशबोध इति वाच्यम्। उक्तानुमानयोः ईश्वरस्य सर्वकर्तृत्वादि प्रतिपादका आगममूलकत्वेन आगमानुपजीवित्वाभावात् न च एवमपि ईश्वरः सर्वज्ञत्वव्याप्यमेयत्ववान् इत्याकारक शाब्दपरामर्शजन्य अनुमितिम् आदाय उक्तदोषतावस्थात्म्येति वाच्यम्। भ्रमात्मक परामर्शजन्यत्वस्य अपि अनुमितौ विशेषणीयत्वात् तादृश बोधीय मुख्यविशेष्यता सम्बन्धावच्छिन्न शब्दभानवान् अशब्दपदार्थ इति सर्वस्य ज्ञानविशेषणतया उक्तश्रुतिजन्यबोधविषयत्वेपि न क्षतिः। निरुक्तसम्बन्धेन शास्त्रविशिष्टत्वरूप शास्त्रिकप्रमाणकत्वमेव शास्त्रयोनित्वम् इति वादान्तरे वक्तव्यम्। वस्तुतस्य वेदस्य परमतात्पर्यम् अवान्तरतात्पर्यं चेति तात्पर्यं द्विविधम्। कृष्णस्यापि वेदस्य ब्रह्मणि परमतात्पर्यं पूर्वभागस्यापि आराध्यब्रह्मतात्पर्यकत्वात् ब्रह्मभिन्ने सर्वत्र अवान्तरतात्पर्यम् इति आकरादौ वक्तव्यम्। स्वीयपरमतात्पर्यविषयतया सम्बन्धावच्छिन्न वेदाभावत्वमेव अशब्दम् इत्यस्यार्थः। शब्दपदस्य वेदपरत्वात् शास्त्रयोनित्वम् अपि उक्तसम्बन्धेन वेदविशिष्टत्वमेव न च एवं मुक्तरूपाय रूपस्य शास्त्रयोनित्वस्य ब्रह्मणि अनुमानादिविषयत्वसत्त्वेपि अविरोधाद् ईश्वरानुमानखण्डनं तदधिकरणभाष्ये विरुध्यते इति वाच्यम्। अप्राप्ते हि शास्त्रम् अर्थवत् इति न्यायेन अनुमानप्राप्ते शास्त्रतात्पर्यासम्भवात् स्वीयपरमतात्पर्यविषयत्वसम्बन्धावच्छिन्न वेदाभाववत्वं च
प्रधानत्वावच्छिन्न अनुयोगिता सम्बन्धेन बोध्यम् इति न जीवादेः अशब्दम् इत्यनेन बोधः। उक्तसम्बन्धसूचनायैव भाष्ये आनुमानिकं प्रधानम् इत्यर्थः इति प्रधानत्वेन उपादानम्। अत्र ब्रह्मपदलक्षणवादिनः यद्यपि अथातशब्दव्याख्यानानन्तरं ब्रह्मशब्दस्य ब्रह्मविषयके लक्षणेत्येव व्याख्यातम् उचितं, तथापि ब्रह्मपदस्य ब्रह्मविषयके लक्षणायां प्रतिपादितायां तन्नियामक आकाङ्क्षापरिहाराय ब्रह्मणः इत्यादि विग्रहादिप्रतिपादकभाष्यसङ्गतिः एतदुक्तं भवति। लक्षणा हि द्विविधा, प्रातिपदिकस्य प्रातिपदिकान्तरार्थे लक्षणा, प्रातिपदिकस्य विभक्त्यर्थविशिष्टे लक्षणा चेति। तत्र आद्या यथा गङ्गायां घोषः इत्यादौ गङ्गापदस्य तीरे, द्वितीया तु राजपुरुष इत्यादौ राजपदस्य राजसम्बन्धिनी, ब्रह्मजिज्ञासेत्यादौ ब्रह्मपदस्य ब्रह्मविषयके च लक्षणा। तत्र आद्यस्थले योग्यता तात्पर्याद्यनुरोधेन लक्षणा, समासस्थले च अनुशासनानुरोधेन। तत्र षष्ठीतत्पुरुषस्थले विग्रहघटिकीभूत विभक्त्यर्थविशिष्टे पूर्वपदस्य लक्षणा, यथा राजपुरुष इत्यादौ राजपदस्य राजसम्बन्धिनी। तथा च ब्रह्मणो जिज्ञासा इत्यादि विग्रहवतः तद्घटकषष्ठ्यर्थवर्णनपरभाष्यस्यापि ब्रह्मपदलक्ष्यार्थनिर्धारणपरत्वात् न सङ्गतिः। षष्ठ्यर्थनिश्चयेन लक्ष्यार्थस्य निर्धारितत्वादेव तदंशमपहाय ब्रह्मशब्देन च स्वभावतो निरस्तनिखिलदोषो अनवधिकाधिरासङ्ख्येयकल्याणगुणगणः पुरुषोत्तमोऽभिधीयते इति भाष्येण शास्त्रार्थ एव व्याख्यातः। न च अत्र भाष्ये अभिधीयते इति शक्तिप्रदर्शनमफलम्, शक्तेः सूत्रजन्यबोधानुपयोगित्वात् इति वाच्यम्। इयं लक्षणा न जहद्वाच्या, वाच्यार्थस्य ब्रह्मणोऽपि शाब्दबोधविषयत्व आदित्याभिप्रायकतया तत्सङ्गतेः। एवञ्च षष्ट्यर्थादिप्रतिपादिकभाष्यानन्तरं ब्रह्मशब्देन च इत्यादि भाष्यात् पूर्वं ब्रह्मपदस्य ब्रह्मविषयके लक्षणा इति पदत्रयम् अध्याहार्यम्। तत्र पूर्वभाष्यस्य लक्ष्यार्थनिर्धारणपरत्वात् उत्तरभाष्यस्य जहद्वाच्यत्व उपपादकत्वान्न पूर्वोत्तरयोः असङ्गतिः, न वा उपपदाद्यार्थ उक्त्यान्यूनता। ब्रह्मणः इति आदिभाष्यस्य अयमर्थः। ब्रह्मणो जिज्ञासेत्यनन्तरम् इति वाक्यम् इति ब्रह्मजिज्ञासेत्यनन्तरम् इत्यस्य विग्रहः इति पूरणीयम्। ब्रह्मणो जिज्ञासा इति वाक्यं ब्रह्मजिज्ञासेति सूत्रघटकांशस्य विग्रह इत्यर्थः। इति शब्दसमभिव्याहारस्थले तत्पूर्ववाक्यस्य श्रोतृग्राह्यतावच्छेदकानुपूर्व्यवच्छिन्नपरतायाः नीलोघट इत्याहेत्यादौ क्लृप्तत्वात् इति शब्दस्य अभेदार्थकत्वाच्च ब्रह्मणो जिज्ञासेति आनुपूर्व्य अवच्छिन्नाभिन्नं वाक्यं ब्रह्मजिज्ञासेति समासप्रतिपाद्यार्थप्रतिपादकत्वे सति तत्प्रयुक्तलोपप्रतियोगिविभक्तिघटिता भिन्नम् इति बोधः।
विग्रहवाक्यं हि समासप्रतिपाद्यार्थप्रतिपादकत्वे सति तत्प्रयुक्तलोपप्रतियोगविभक्तिघटितम् स्वस्य स्वसजातीयसमासव्यक्त्यान्तरस्य च वारणाय विशेष्यदलं घटकस्य रूपमिति वाक्यं ब्रह्मजिज्ञासेत्यस्य विग्रह इति प्रयोगवारणाय सत्यन्तरम् तत्र तावन्नैयायिकाः हृद्योगषष्ट्या अपि सम्बन्धत्वेन एव कर्तृत्वादिकम् अर्थो न तु कर्तृत्वत्वादिना षष्ठीसामान्यस्य सम्बन्धत्वावच्छिन्न एव शक्ति अङ्गीकारात् संयोगादिसम्बन्धसत्त्वेऽपि नेदं चैत्रस्य वास इत्यादौ स्वत्वादिसम्बन्धविशेषबोधतात्पर्येण यत्र नै प्रयुज्यते तत्र विशेषरूपेणैव षष्ठ्या लक्षणैव सुविभक्तो न लक्षणेति प्रवादस्य अनुशासनासत्वे एकविभक्तेः अपरविभक्त्यर्थे न लक्षणा इत्येतत् परत्वात् अनुशासनसत्त्वे तु लक्षणात् दृश्यते यथा हृद्योगषष्ठ्याः कर्तृत्वकर्मत्वाद्यवच्छिन्ने ग्रामस्य गन्ता चैत्रस्य पाक इत्यादौ ग्रामकर्मकगमनचैत्रकर्तृकपाकादिबोधस्य अनुभाविकत्वात् उक्तस्थलेऽपि कर्मत्वप्रकारकबोधनाङ्गीकारे सम्बन्धत्वेन कर्मत्वबोधस्य षष्ठी शेषे इत्यनेनैव उपपत्तेः कर्तृकर्मणः कृति इत्यस्य वैयर्थ्यं दुर्वारं न च भारतस्य श्रवणम् इत्यत्र कर्मणि द्वितीया इत्यनेन भारतं श्रवणम् इति प्राप्तमिति तन्निषिध्यते कर्तृकर्मणोः कृति इत्यनेन कर्तृत्वकर्मत्वबोधार्था षष्ठ्येव साधुः न तु द्वितीयेति द्वितीयायाः असाधुत्वप्रतिपादकतया तत्सार्थकम् षष्ठी तु शेषे षष्ठीति अनेनैवेनेति वाच्यम् न लोकेत्यादिना निष्ठादियोगे षष्ठ्या निषेधवैफल्यापत्तेः कर्तृकर्मणोः कृतीत्यनेन यदि कर्तृकर्मकृद्योगे कर्मत्वादिबोधार्थं षष्ठी विहिता स्यात् तदा निष्ठादियोगे तस्याः प्रसक्तौ न लोकेत्यादिना निष्ठादियोगे षष्ठ्याः निषेधो युक्तः तस्मात् कृद्योगे षष्ठीतः कर्मत्वत्वादि प्रकारबोधकः एव उपेयः अनन्यलभ्यस्यैव शब्दार्थत्वात् किन्तु लक्षणैव इति वदन्ति एतत् सर्वम् अभिप्रेत्य उक्तं श्रुतप्रकाशिकायां कर्मणि द्वितीयेतिवत् कर्तृकर्मणः कृते सप्तम्यन्तनिर्दिष्टयोः कर्तृकर्मणोरभिधेयत्वम् अनुशासनस्वारस्यानुगुणमिति भाष्यकाराभिप्रेतः परिहारः इति सम्प्रदायः अविस्तृताः सुगम्भीराः रामानुजमुनिर्गिरः दर्शयन्तु स्वभावेन स्वं भावमखिलं दृढम्